जय शनिदेव दोस्तों शनिवार का दिन शनिदेव भगवान को समर्पित होता है। जो भी भक्त शनिवार को जो शनिदेव की सच्चे मन से पूजा अर्चना करता है, उनके मंत्रों का जाप करता है, जो उस व्यक्ति पर शनिदेव की कृपा सदा सदा के लिए बनी रहती है। कहा जाता है कि जिन भक्तों पर शनिदेव का आशीर्वाद प्राप्त होता है वह रंग से भी राजा बन जाता है और उसको जीवन में सारे कष्ट दर्द दूर हो जाते हैं। तो दोस्तों आज हम आपके लिए शनिदेव का एक ऐसा मंत्र, चमत्कारी मंत्र लेके आए हैं और बताने जा रहे हैं, जिसका 108 बार जाप करने मात्र से ही आपके जीवन में, परिवार में खुशियां आ जाएगी, संतान पर कृपा बरसने लगेगी, संकट दूर हो जाएंगे। साथ ही इस मंत्र के प्रभाव से शनि दोषों से भी मुक्ति मिलती है और भक्तों पर शनिदेव की कृपा हमेशा हमेशा के लिए बनी रहती है। मनचाहा फल वर प्राप्त होता है। माता पिता बच्चों का स्वास्थ्य हमेशा ठीक रहता है। घर के सभी आपसी क्लेश हमेशा के लिए मिट जाते हैं। व्यवसाय से लेकर छोटे बड़े हर कारोबार में वृद्धि होगी। शनिदेव सिर्फ खुश ना होकर अपने भक्तों की सभी मनोकामनाएं पूरी करता है। और दोस्तों ऐसे में आपको इस मंत्र का 108 बार जाप करने मात्र से, आप इस मंत्र का 108 बार जाप करते हैं तो भगवान शनिदेव आप पर अपनी कृपा दृष्टि बरसा देंगे और आपके सभी बिगड़े कार्य भी बनने लगेंगे। साथ ही धन का ऐसा भंडार लगेगा कि आप जीवन भर समाप्त नहीं होगा। बस आपको इस मंत्र का 108 बार जाप करना है। यदि किसी कारणवश आप इस मंत्र का जाप करने में असमर्थ है तो दोस्तों अपने इस मंत्र का घर या व्यापार दुकान में मोबाइल फोन चलाकर 108 बार पूरा सुने। साथ ही प्रिय दोस्तों यदि आपके शनिदेव का आशीर्वाद प्राप्त अपने ऊपर प्राप्त करना चाहते हैं, संपूर्ण परिवार पर पाना चाहते हैं, तो इस हमारे इस वीडियो के दिल से लाइक करके हमारे चैनल ज्ञान का सागर को सब्सक्राइब कर लीजिएगा। कमेंट बॉक्स में जय शनिदेव अवश्य लिखे, जिससे शनिदेव के चरणों में आपके सभी भक्तों की हाजिरी लग जाएगी। तो दोस्तों मंत्र कुछ इस प्रकार हैं, वीडियो को बिल्कुल भी स्किप ना करें और दोस्तों हमेशा ज़्यादा से ज़्यादा वीडियो को शेयर कीजिए ताकि सभी लोगों का भला हो सके, शनिदेव की कृपा सभी लोग पा सके, अपने जीवन में खुशियाँ सभी लोगों को पाने का हक है। तो दोस्तों प्लीज़ वीडियो को बहुत ज़्यादा दिल खोल के शेयर करा दिया करो ताकि सभी लोगों का भला हो सके। बच्चों पर आशीर्वाद प्राप्त करना चाहते हैं तो प्लीज़ इस वीडियो के माध्यम से आप सभी को रिक्वेस्ट करती हूँ कि आप इसमें अपना सहयोग ज़रूर दें, क्योंकि हर काम में हर आदमी की सहायता जरूरी होती है। तो चलिए दोस्तों ऐसे में शनिदेव भगवान की कृपा प्राप्त करना चाहते हैं तो हम वीडियो को शुरू करते हैं। तो चलिए दोस्तों मंत्र हमारा इस प्रकार है। ओम नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। ॐ नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। ॐ नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। ॐ नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। ॐ नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। ॐ नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। ॐ नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। ॐ नीलांजन समाभासे रविपुत्रे यमाग्रजं छायामातण्ड संभूत ते नमामि शनिश्चरम्। नीलाञ्जन समाभासि रविपुत्रे यमाग्रजम् छायामातण्डसम्भूतते नमामि शनिश्चरम्। ॐ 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 नीलाञ्जन समाभासि रविपुत्रे यमाग्रजम् छायामातण्डसम्भूतते नमामि शनिश्चरम्। नीलाञ्जन समाभासि रविपुत्रे यमाग्रजम् छायामातण्डसम्भूतते नमामि शनिश्चरम्। ॐ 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 नीलाञ्जन समाभासि रविपुत्रे यमाग्रजम् छायामातण्डसम्भूतते नमामि शनिश्चरम्। रञ्जन समाभासि रविपुत्रे यमाग्रजम् छायामातण्डसम्भूतते नमामि शनिश्चरम्। ॐ नीलाञ्जन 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 समाभासि रविपुत्रे यमाग्रजम् छायामातण्डसम्भूतते नमामि शनिश्चरम्। भञ्जन् समाभासि रविपुत्रे यमाग्रजम्। छायामातण्डसम्भूतते नमामि शनिश्चरम्। ॐ नीलाञ्जन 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 समाभासि रविपुत्रे यमाग्रजम्। छायामातण्डसम्भूतते नमामि शनिश्चरम्। ॐ भञ्जन् समाभासि रविपुत्रे यमाग्रजम्। छायामातण्डसम्भूतते नमामि शनिश्चरम्। ॐ नीलाञ्जन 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 समाभासि रविपुत्रे यमाग्रजम्। छायामातण्डसम्भूतते नमामि शनिश्चरम्।